उमामहेश्वरस्तोत्रं। नमः शिवाभ्यां नवयौवनाभ्यां परसि पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्च विष्णुवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्बारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधायां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितकराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां खट्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषताभ्याम् अकुण्ठिताभ्यां स्मृतिसंवृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वनरलोचनाभ्यां राकाशशाङ्काभमुकाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वक्षदामलिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेत् द्वादशकं नरो यः स सर्वसौभाग्यं फलानि भुक्ते शतायुरन्ते शिवलोकमेति।